येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः पुनः अत्र कारकप्रकरणवर्गे स्वागतम्। इदानीं गतसप्ताहस्य विषयम् अनुवर्तते। गतसप्ताहे वयम् अकथितं च इति सूत्रं पूर्णं पठितवन्तः। तदनन्तरं तत्र एकं वार्तिकम् आरब्धवन्तः। एवमस्ति तत्र अकर्मकधातुभिः देशः कालः भावः गन्तव्यो अध्वा च कर्मसंज्ञक इति वाच्यम् इति तत्र वार्तिकं वयं दृष्टवन्तः। वार्तिके एवमस्ति, अकर्मक अनन्तरम् अकर्मकधातुभिः सह योगे। एतस्य विवरणं तु मया गतदिवसे तु कृतमस्ति। धातुभिः सह योगे देशः स्थानवाचकशब्दः, यदा कुरुपाञ्चालादि देशवाचकः, माससंवत्सरादि कालवाचकः, क्रियावाचकः, क्रोशादि मार्गपरिमाणवाचकश्च कर्मसंज्ञां प्राप्नोति इति अस्ति। उदाहरणाय अत्र कालवाचकस्य एकम् उदाहरणं तत्र दत्तमस्ति। छात्रः सप्ताहं वसति। छात्रः सप्ताहं वसति इति अत्र वसु धातुः अस्ति। वसु धातुः अकर्मकः धातुः अस्ति। अकर्मकः धातुः अस्ति चेदपि तत्र किं भवति, अकर्मकधातुः भवति चेत् पुनः तस्मिन् वाक्ये तु कर्म न भवति, कारणं तद् अकर्मकः अस्ति। परन्तु अत्र विशेषविधिः अस्ति। अत्र अकर्मकधातुः अस्ति चेदपि तद्योगे तथापि इति, तस्मादेव तथापि तद्योगे सप्ताहस्य कर्मत्वं भवति। सप्ताहस्य कर्मत्वं भवति। किमर्थं सप्ताहस्य कर्मत्वं भवति? अत्र अकर्मकधातुभिर्योगे देशः कालः भावः गन्तव्यो अध्वा च कर्मसंज्ञक इति वाच्यम् इति वार्तिकेन इति नियमानुसारम् अत्र सप्ताह इति कालवाचकस्य शब्दस्य कर्मसंज्ञा प्राप्तिः भवति। कर्मसंज्ञा भवति कारणम् अत्र कालवाचकः अस्ति। सप्ताहं नाम मास संवत्सर सप्ताह सर्वं कालवाचकशब्दाः। तर्हि वसति इति अकर्मकधातु, तेन सह योगे सप्ताहम् इति कालवाचकस्य तत्र कर्मसंज्ञा भवति। ततः द्वितीया कर्मणि द्वितीया इति सूत्रेण तत्र भवति। सप्ताहशब्दः कालवाचकः इति उक्तं तत् इति एकम् उदाहरणं तत्र दृष्टम् अस्माभिः। तदनन्तरं पुनः अग्रिमम् उदाहरणमस्ति। अपरमेकम् उदाहरणमपि अत्र अस्ति। सः गोदोहं तिष्ठति। सः गोदोहं तिष्ठति। गोदोहः नाम काचन क्रिया अस्ति। गौः दोहनं, दोहनमिति क्रिया अस्ति। अत्र तिष्ठति इति अस्ति क्रियापदं। तिष्ठति इति क्रियापदे स्थाधातुः अकर्मकः अस्ति। तिष्ठति इति क्रियापदं, तस्य धातुः अस्ति स्थाधातुः। स्थाधातुः अकर्मकः। तथापि अकर्मकधातुः योगे तत्र किमस्ति, तथापि तद्योगे गोदोहस्य कर्मत्वं। कारणं गोदोहः क्रियावाचकः, तत्र स्थाधातुः अकर्मकः। अकर्मकस्थाधातुभिः धातुना सह गोदोह इति क्रियावाचकस्य योगेन तस्य कर्मत्वं प्राप्नोति अनेन वार्तिकेन। ततः द्वितीया भवति। कर्मणि द्वितीया इति सूत्रेण तत्र किं भवति, कर्मणि द्वितीया इति सूत्रेण तत्र कर्मसंज्ञा भवति। कर्मणि द्वितीया इति द्वितीया विभक्ति भवति।
गोदोह शब्दः क्रियावाचकः। गोदोह शब्दः क्रियावाचकः। प्रकृतवाक्ये तु गोदोहनकालः विवक्षितः गोदोह शब्देन। अत्र वस्तुतः क्रिया अस्ति गोदोहः, परन्तु किमस्ति अत्र किञ्चित् कालविवक्षा अस्ति। कथं कालविवक्षा अस्ति? कश्चन आगतवान्, स कियत् कालपर्यन्तं तत्र तिष्ठति, स्थितवान्? गोदोहं तिष्ठति इत्युक्ते गोदोहनकालं तिष्ठति इत्यर्थः। गोदोहं तिष्ठति इत्यस्य, गोदोहं तिष्ठति इत्यस्य आशयः एषः अस्ति, गोदोहनकालं सः तिष्ठति इत्यर्थः। परन्तु गोदोह शब्दः क्रियावाचकः, अत्र कालः विवक्षितः अस्ति, अर्थात् गोदोहं तिष्ठति इत्युक्ते। एवं प्रकृतवाक्ये तु गोदोहनकालः विवक्षितः गोदोह शब्देन इति। अतः गोदोहनकालं तिष्ठति, गोदोहनकालं तिष्ठति इत्यर्थः गोदोहं तिष्ठति इत्यस्य। एवं अत्र किञ्चित् विशेषनियमः तत्र किमस्ति? इदमत्र ज्ञेयं सप्ताहोऽपि कालवाचकः, गोदोहोऽपि अन्ते कालवाचकः एव। कारण तत्रापि कालमेव दर्शयति, गोदोहः अपि अन्ते कालवाचकः भवति। अतः किमर्थं द्वयोः उपादानम् इति एकः विषयः अस्ति। तत्र किमर्थम् उभयत्रापि कालवाचकत्वमस्ति, सप्ताहः अपि कालवाचकः, गोदोहः अपि कालवाचकः एव, तर्हि किमर्थम् उभयोः इति प्रश्नस्य उभयोः उपादानं प्रयोगः। तर्हि तस्य उत्तरम् अत्र कालशब्देन लोके कालत्वेन प्रसिद्धस्यैव ग्रहणं भवति। इत्युक्ते सप्ताहादीनां गोदोहः इति लोके कालत्वेन स्वीकृतः अर्थः तस्य नास्ति। गोदोहः इति क्रिया एव, गोदोहः इति क्रिया एव। तर्हि अत्र कालशब्दस्य का विवक्षा अस्ति? कालशब्दस्य विवक्षा एवमस्ति, अत्र कालशब्देन लोके कालत्वेन, कालशब्देन लोके कालत्वेन प्रसिद्धस्यैव तत्र किं भवति? ग्रहणं भवति। गोदोहस्तु तथा न, गोदोहस्तु न तथा, गोदोहः तथा नास्ति। गोदोहः लोके क्रियात्वेन स्वीकृतः अस्ति, कालत्वेन नास्ति, तत्र क्रियात्वेन तस्य स्वीकारः अस्ति। तस्मादेव उभयोरपि प्रयोगः तत्र कृतः। कालस्य भिन्नं दत्तमस्ति, अनन्तरं गोदोहस्य भिन्नं दत्तमस्ति तत्र क्रिया इति तद्विशेषनियमः तत्र एवमस्ति इति तस्य। अन्यथा संशयः भवति, सप्ताहः इत्यपि कालः, गोदोहं तिष्ठति इत्यत्रापि कालत्वमेव विवक्षितमस्ति, तर्हि कथम् इति प्रश्नस्य एतत् उत्तरमस्ति। अहोरात्रसमूहस्य सप्ताहादेः एव ग्रहणं भवति, गोदोहस्तु न तथा। अत्र कालशब्देन इत्युक्ते अस्मिन् वार्तिके कालशब्देन लोके कालत्वेन प्रसिद्धस्यैव ग्रहणं भवति इति सः विषयः अत्र समाप्तः। तर्हि एवमस्ति, भवन्तः टेक्स्ट भवन्तः द्रष्टुं शक्नुवन्ति। अकर्मकधातुभिर्योगे देशः कालः, तत्र देशः कालः भावः, भावः इत्युक्ते क्रिया, भावः गन्तव्यो अध्वा, एवं पश्य, गन्तव्यो अध्वा च कर्मसप्ञक इति वाच्यं। कुरून् स्वपिति इति प्रथमम् उदाहरणं। कुरून् स्वपिति इत्यस्य, कुरून् स्वपिति इत्युदाहरणे स्पष्टमस्ति, तत्र किमस्ति? कुरून् स्वपिति इत्यत्र कुरुदेशे इति अर्थात् स्वपिति इति तत्र धातुः स्वप, तत्र स्वपधातुः अकर्मकधातुः अस्ति, अकर्मकधातुः अस्ति, तेन सह कुरुशब्दस्य योगः, तेन सह कुरुशब्दस्य योगेन तत्र किं भवति? तत्र तस्मात् अनेन वार्तिकेन कर्मसंज्ञा भवति। कर्मणि द्वितीया इति द्वितीया विभक्ति, कुरून् इति तत्र भवति। कुरून् इति तत्र प्रयोगः भवति। देवदत्तः कुरून् स्वपिति इति करोतु, देवदत्तः कुरून् स्वपिति इति करोति चेत् किञ्चित् वाक्यं पूर्णं भवति, अन्यथा वाक्यस्य पूर्णता नास्ति, तत्र कर्तृवाचकः शब्दः तत्र न दृश्यते। कुरु देवदत्तः कुरून् स्वपिति इत्युक्ते देवदत्तः कुरुदेशे निद्राति इत्यर्थः भवति।
तर्हि तत्र स्वपधातुः अस्ति, स्वपधातुः अस्ति कुरुषु निद्रां करोति इत्यर्थः। तर्हि तदेकम् उदाहरणं। तत् कस्य उदाहरणमस्ति? कुरुन् देशवाचकशब्दस्य उदाहरणमस्ति। देशवाचकशब्दः कुरु इति देशवाचकशब्दः। अकर्मकधातुभिः योगे देशः इत्यस्य सुप इति अकर्मकधातु, तस्मात् योगे कुरु इति भवति इति प्रथमम् उदाहरणं देशवाचकस्य। अत्र कालवाचकस्य अस्ति मासम् आस्ते इति अस्ति। मासम् आस्ते, तत्रापि देवदत्तः मासम् आस्ते, मासं तिष्ठति, मासं वसति इति वा अर्थः तत्र अस्ति इति अर्थे तशब्दः अस्ति। मासम् आस्ते इति तत्र काल आस धातु, आस धातोः प्रयोगे तत्र किं भवति? तत्रापि एवमेवमस्ति। आस धातुः अस्ति, आस धातोः प्रयोगे अपि तदपि अकर्मकधातुः अस्ति। तर्हि तस्मात् तत्र मासम् इति तत्र कालवाचकशब्दः, ते अकर्मकधातुभिः योगे देशः अनन्तरं कालः। अत्र मासम् इति कालवाचकः शब्दः, कालवाचकशब्दः इति कृत्वा आसधातु अकर्मकधातु अकर्मकक्रिया तेन सह योगे अकर्मकधातुना सह मासशब्दस्य कालवाचकस्य योगे तत्र अनेन वार्तिकेन द्वितीय कर्मसंज्ञा कर्मणि द्वितीया इति सूत्रेण तत्र द्वितीया विभक्ति। तृतीयम् उदाहरणं क्रियावाचकस्य भावः इति। अकर्मकधातुभिर्योगे देशः अभवत् कुरुन्सुप् इति, कालः अभवत् मासमास्ते इति। इदानीं भावः क्रियावाचकं, क्रियावाचकस्य उदाहरणं किमस्ति? गोदोहमास्ते, गोदोहं तिष्ठति इति पूर्वम् अस्माभिः दृष्टं, तदेव अत्र चिन्तनीयम्। आस्ते इति तिष्ठति इति समानार्थे। क्रोशमास्ते, क्रोशमिति गमन, क्रोशमास्ते इति गन्तव्यो अध्वा इत्यस्य उदाहरणम् अस्ति। गन्तव्यो अध्वा इति क्रोशम् आस्ते, क्रोशम् आस्ते इत्युक्ते तत्र क्रोशं यावत् तिष्ठति इत्यर्थः। गन्तव्यत्वविशेषणम् इति अध्ववाचकशब्दः अस्ति एषः, अध्वपरिमाणम् अस्ति। मार्गवाचक क्रोशमिति पुरातनकालस्य यदा मैल् किलोमीटर् इत्यादिवत् एक दूरस्य किं भवति तत्र परिमाणवाचकः शब्दः, दूरपरिमाणवाचकः शब्दः अस्ति। क्रोशम् आस्ते इति क्रोशपर्यन्तम् अस्ति इत्यर्थः। तर्हि तत्रापि यदा पर्वतः क्रोशम् आस्ते इति, अर्थात् किञ्चित् एतावत् दूरपर्यन्तं तत्र पर्वतः अस्ति इत्यर्थः। तर्हि एवं तत्र तादृश अर्थः भवति तस्य। तस्मात् तस्यापि क्रोशमास्ते इति उदाहरणं। गन्तव्यो अध्वा इत्यस्य उदाहरणं। क्रोशमिति गन्तव्यो अध्वा अस्ति, मार्गः अस्ति। तदनन्तरं तत्र अकर्मकधातुः अस्ति आस, तेन सह योगे क्रोशशब्दात् अनेन वार्तिकेन कर्मसंज्ञा अनन्तरं द्वितीया विभक्ति, तथा एवं क्रोशम् इति द्वितीया भवति। तर्हि एवम् एतानि चत्वारि उदाहरणानि अत्र समाप्तानि। तेन सह एतद् वार्तिकमपि अत्र समाप्तमस्ति। वस्तुतः एतत् सूत्रम् अकर्मकधातुभिर्योगे इत्यादि भाष्ये अस्ति वा इति पृच्छति चेत् भाष्ये नास्ति इति तस्य उत्तरं। पश्यतु, एतदस्ति अकर्मकधातुभिर्योगे इत्यादि वचनं भाष्येन दृश्यते। तत्र अकर्मकाणां कर्मसंज्ञा तत्र एवं कृतमस्ति। अन्यथा कालाध्वनोः अत्यन्तसंयोगे इति एकं सूत्रम् इतोपि अस्ति, तदग्रे वयं पश्यामः। तदा तस्मिन् सन्दर्भे अहं तस्मिन् विषये विवरणं करिष्यामि। तत्र कालवाचकशब्दानाम् अनन्तरं मार्गपरिमाणवाचकशब्दसंयोगे तत्र कर्मसंज्ञा भवति इति तत्र पूर्वमस्ति, अग्रे भविष्यति। तस्मिन् सन्दर्भे अहम् एतस्मिन् विषये किञ्चित् इतोपि विवरणम् अहं करिष्यामि। तावत् इदानीं वयम् अग्रे गच्छामः। अणिकर्ता सणौ इति अग्रिमं सूत्रमस्ति। एतद् अग्रिमसूत्रमस्ति, किञ्चित् दीर्घं सूत्रमस्ति। पश्यतु,
गतिबुद्धि प्रत्यवसानार्थ शब्दकर्म गतिबुद्धिप्रत्यवसानार्थ शब्दकर्मा कर्मकाणामणिकर्तासनौ एतस्य एतस्य सूत्रस्य आरम्भात् पूर्वम् अहं किञ्चित् एतस्य पार्श्वभूमिं वदामि। तदनन्तरं वयम् एतं सूत्रं प्रति गच्छामः। तत्र एवमस्ति, कानिचन यदा व्याकरणं प्रयोगान् यदि वयं जानीमः तर्हि तद् व्याकरणम् अवगमनं सरलं भवति। यदि भाषामेव वयं न जानीमः तर्हि व्याकरण अध्ययनं नाम बहु कठिनं भवति। तस्मात् प्रयोगाणां परिचयः व्याकरण अध्ययनाय किञ्चित् अनिवार्यमस्ति। तदर्थमेव अहम् इदानीं किञ्चित् पूर्वभूमिकां दर्शयामि। अत्र एतत् पश्यतु भवतां पुरतः। अत्र पश्यतु, एकवाक्यम् अधः अस्ति, बालः विद्यालयं गच्छति इति एकं वाक्यमस्ति। बालः विद्यालयं गच्छति। तस्य अनन्तरं तत्र अपरमेकं वाक्यमस्ति, पिता बालं विद्यालयं गमयति इति अपरम् एकं वाक्यमस्ति। एतस्य भेदः नाम कथमस्ति इत्युक्ते, प्रथमवाक्ये गच्छति इति क्रियापदमस्ति, द्वितीये वाक्ये गमयति इति क्रियापदमस्ति। भेदः नाम एषः महत्त्वपूर्णः भेदः अस्ति। एकत्र प्रथमवाक्ये गच्छति इति अस्ति, द्वितीये वाक्ये गमयति इति अस्ति। भेदः नाम प्रथमवाक्ये सामान्यक्रिया अस्ति, द्वितीये वाक्ये प्रयोजकक्रिया अस्ति। गमयति इति गच्छति इत्यस्य प्रयोजकक्रिया इति उच्यते। तत्र प्रयोजकक्रियाविषये किञ्चित् वदामि। एकः सम्प्रदायः, प्रयोजकक्रिया इत्युक्ते प्रेरणार्थकक्रिया अस्ति। यदा गच्छति इत्यस्मात् गच्छन्तं प्रेरयति अथवा पठति इति उदाहरणं स्वीकरोतु, पचति इति उदाहरणं स्वीकरोतु। तत्र सर्वत्र किं भवति, एतेषु उदाहरणेषु पचति वा पठति वा तादृश किमपि क्रियापदं स्वीकरोतु, तत्र एवं वैशिष्ट्यमस्ति, तत्र प्रयोजकक्रिया इत्यपि भवति। यदा वयं जानीमः भावकर्म इति क्रिया भवति, यदा पठति पठ्यते, पचति पच्यते इत्यादि यदा भवति, तद्वत् प्रयोजकक्रिया इत्यपि भवति। प्रयोगं तु भवन्तः एतस्य जानन्ति एव, कारणम् एतत्तु वयं सर्वदा सामान्यव्यवहारे एतेषां क्रियापदानां प्रयोगं वयं कुर्मः। तत्र तु एतत् नवीनं किमपि नास्ति। परन्तु एतस्य क्रियायाः नाम तत् टेक्निकली तस्य किं वदति, पारिभाषिकरूपेण तस्य नाम अस्ति, किं वदति, प्रयोजकक्रिया इति भवति। सर्वेभ्यः धातुभ्यः एतादृशी क्रिया भवति। यदा उदाहरणाय पठति इति एकं क्रियापदं पश्यतु, पठति इति क्रियापदं भवति। तर्हि तस्य प्रयोजकक्रिया नाम किं भवति, पाठयति इति भवति। एतस्य प्रयोजकक्रिया भवति। एवम् अपरमेकम् उदाहरणं पश्यामः, पचति इति क्रियापदं भवति, तस्मात् किं भवति, तस्य प्रयोजकक्रिया पाचयति इति भवति। धातोः एवं भवति। यदा एवमेव गच्छति इत्यस्य गमयति इति तत्र दत्तमस्ति। तर्हि अस्य वैशिष्ट्यं नाम एतत् निचन्तक्रिया, निचन्त भवति, अर्थात् तत्प्रयोजको हेतुश्च इति कश्चन नियमः। तदनुसारम् एकः निच् प्रत्ययः भवति। तस्मादेव एतस्य क्रियायाः निचन्तक्रिया भवति। एतत् किं भवति, तत्र पठ इति धातुः भवति। तदेकवारं तस्य दर्शयामि अहं, तदनन्तरं वयम् अग्रे गच्छामः। यदा पठ इति धातुः भवति, पठ इति धातोः तत्र किं भवति, एकः प्रत्ययः भवति। कः प्रत्ययः भवति, निच् प्रत्ययः भवति। पठ धातोः कस्मिन् अर्थे, प्रयोजकार्थे तत्प्रयोजको हेतुश्च इति तत्र निच् इति प्रत्ययः भवति।
निच् इति एकः प्रत्ययः एकक्षणं निच् इति प्रत्ययः भवति ये नवीनतया ये पठन्ति तेषां कृते एतद् विवरणमस्ति निच् पूर्वछात्राः भवन्ति ते तु जानन्ति एव पठधातोः निच् प्रत्ययः भवति निच् प्रत्ययः भवति चेत् निच् प्रत्यये किं भवति तदनन्तरं पुनः यदा निच् प्रत्ययः भवति चेत् तत्र नकारः तस्यापि लोपः भवति चुटु इति चकारस्यापि लोपः भवति तर्हि किम् अवशिष्यते तत्र पठ इत्येव पठ इति धातु भवति तस्मात् किं भवति इ इति अवशिष्यते तर्हि अत्र नकारः इत् अस्ति इति कृत्वा तस्य किं भवति तत्र वृद्धिः भवति धातोः अचोजनि धातोः वृद्धिः भवति चेत् तत्र किं भवति वृद्धिः भवति चेत् पकारस्य वृद्धिः भवति तर्हि किं भवति पाठ इति भवति पाठ इति तत्र भवति पाठ प्लस ई प्लस किं भवति शप्पु प्रत्ययः भवति शप्पु प्रत्ययस्य तत्र कर्तरि शप्पु प्रत्ययः भवति चेत् तस्य किं भवति अनुबन्धलोपे अ इति भवति तदनन्तरं प्रथमा एकवचनस्य ति प्रत्ययः भवति एवं तत्र भवति तर्हि तत्र ये पाठी इति भवति पाठी पश्यतु पाठ इ पाठी इति केवलम् एकमेव उदाहरणं दर्शयामि पाठी इति भवति अनन्तरम् अ भवति अनन्तरं ति भवति राइट पाठे इति भवति तस्य गुणः भवति सार्वधातुकार्थधातुकयोः इति तर्हि पाठे आ अनन्तरं ति इति भवति तदनन्तरम् अयादेशः भवति ए प्लस आ अय तर्हि पा इति भवति ठा भवति या भवति पश्यतु पाठय प्लस ति इति पाठयति इति भवति पाठयति इति भवति तर्हि एवं पठति इति सामान्यक्रिया तस्य प्रयोजकक्रिया अस्ति पाठयति इति पाठयति इत्यस्य कः अर्थः पठन्तं प्रेरयति इति पाठयति पठन्तं प्रेरयति इति पाठयति पचन्तं प्रेरयति इति पाचयति एवं सर्वेभ्यः धातुभ्यः एतद् भवति यदा पिबति पिबति इत्यस्य किं भवति पा धातुः अस्ति पा धातुः अस्ति इति पचन् पिबन्तं प्रेरयति इति पाययति इति रूपं भवति पाययति इति भवति पचति पाचयति गच्छति गम धातुः अस्ति गम धातुः अस्ति इति कृत्वा तस्य प्रयोजकक्रिया गमयति इति भवति या क्रिया प्रयोजकक्रिया भवति तां क्रियां यः करोति सः प्रयोजककर्ता इति वदति प्रयोजकक्रियायाः कर्ता प्रयोजककर्ता इति भवति येन द्वारा तद् भवति तत् प्रयोज्यकर्ता भवति तर्हि पश्यतु पूर्वोक्तवाक्येषु इदानीम् एतद् भवन्तः उक्तवन्तः तर्हि ज्ञातवन्तः तर्हि पठति इति क्रिया सामान्यक्रिया अस्ति अत्र निच् नास्ति अत्र निच् नास्ति चेत् सामान्य एतस्य क्रियायाः नाम किं भवति ण्यन्तक्रिया इत्यपि वयं वक्तुं शक्नुमः किं वक्तुं शक्नुमः ण्यन्तक्रिया ण्यन्तक्रिया इति प्रयोजकक्रिया नाम किं भवति ण्यन्तक्रिया इति उच्यते ण्यन्त एवम् एकः सामान्यव्यवहाराय तस्य ण्यन्तक्रिया इति लोके तत्र वयं व्याकरणं यदा पठामः तत्र एवं प्रयोगः अस्ति ण्यन्तप्रयोगः इति उच्यते ण्यन्त किमर्थं णि अन्ते अस्ति इति कृत्वा ण्यन्त इति उच्यते ण्यन्तक्रिया भवति णि अन्ते अस्ति इति
तर्हि णि इति कुत्रचित् दृश्यते, णि नौ इत्यादिकम् उक्ते चेत् ण्यन्ते इत्यर्थं, ण्यन्तक्रिया इति। अत्र णि नास्ति। तस्मात् व्याकरणशास्त्रे अत्र किं प्रतिपादयति, एतस्य तत्र नाम भवति, तत्र एषा क्रिया तु कथं व्यवहारे भवति, एतस्य व्यवहारः तत्र ण्यन्त इति न भवति, तत्र किं भवति, एतस्य व्यवहारः लोके अण्यन्त इति क्रिया भवति। तर्हि पठति इति अण्यन्तक्रिया, पाठयति इति ण्यन्तक्रिया। शास्त्रे पुनः एतस्यैव तत्र एवमपि तत्र अस्ति, अणि इति तत्र एतत् अणि इति दृश्यते, तत्र अत्र पश्यतु एकक्षणम्, एतस्यैव तत्र किं भवति, एवमपि कुत्रचित् अणि इत्युक्ते पठति, अनन्तरं नि इत्युक्ते एतत् भवति पाठयति इति, अर्थात् निच् प्रत्ययसहितमस्ति। अथवा इदानीं पश्यतु, पाठयति इत्युक्ते ण्यन्तक्रिया, अथवा णि इति केवलं वदति चेदपि नौ इति वदति, णि इत्युक्ते नौ इति ण्यन्ते इति भवति, तत् सूत्रे वयं पश्यामः। पठति इत्यस्य अण्यन्तक्रिया इति अस्ति। तर्हि पाठयति इत्यस्य प्रयोजकक्रिया अथवा ण्यन्तक्रिया इति व्यवहारः, पठति इत्यस्य अण्यन्तक्रिया अथवा अणि इति। एतद् भवन्तः किञ्चित् मनसि स्थापयित्वा वयम् अग्रे गच्छामः। तर्हि अत्र पश्यतु, अस्मिन् वाक्ये एवं पश्यतु, अत्र बालः विद्यालयं गच्छति, पिता बालं विद्यालयं गमयति इति वाक्यं। पश्यतु, प्रथमक्रिया सामान्यक्रिया अथवा अण्यन्तक्रिया, अत्रत्य क्रिया द्वितीया क्रिया गमयति इति क्रिया, तस्य किं भवति, तत्र अण्यन्तक्रिया अस्ति अथवा प्रयोजकक्रिया अस्ति। द्वितीयवाक्यस्य वैशिष्ट्यं नाम तत्रापि द्विकर्मकत्वम् अस्ति। पश्यतु, बालम् इति कर्म अस्ति, विद्यालयम् इति कर्म अस्ति, रैट्। यदा अकथितं च इति सूत्रं वयं दृष्टवन्तः, तत्र वयं दृष्टवन्तः न, गां दोग्धि पयः इति, तत्र द्विकर्मकप्रयोगः आसीत्। अत्रापि द्विकर्मकत्वम् अस्ति। कथं द्विकर्मकत्वम् अस्ति, बालम् इत्यपि अस्ति, विद्यालयः इति अस्ति। प्रथमवाक्ये बालः कर्ता अस्ति, प्रथमवाक्ये बालः कर्ता अस्ति। द्वितीयवाक्ये सः कर्ता, यदा अत्र क्रिया परिवर्तिता, ण्यन्तक्रिया आगता, तर्हि प्रयोजककर्ता अस्ति पिता। इदानीं गमयति इत्यस्य कर्ता, गमयति इति व्यापारस्य आश्रयः पिता, गमनव्यापारस्य गमयति इति प्रेरणा प्रयोजककर्ता। गच्छति इत्यत्र गमनानुकूल संयोगानुकूल व्यापारः, तस्य आश्रयः अस्ति बालः। तर्हि प्रथमवाक्ये व्यापाराश्रयः अस्ति बालः कर्ता, द्वितीये वाक्ये व्यापाराश्रयः पिता अपि अस्ति, बालः अपि अस्ति, उभौ अपि अस्ति खलु। एकः गमयति, अपरः गच्छति, तर्हि उभयोः अपि व्यापाराश्रयत्वम् अस्ति द्वितीये वाक्ये। तर्हि अण्यन्तकर्ता अथवा तत्र प्रयोज्यकर्ता, प्रथमवाक्यस्य कर्ता द्वितीये वाक्ये कर्म अभवत् इति भेदः, परिवर्तनं। स्पष्टं खलु। बालः विद्यालयं गच्छति इत्यत्र बालः व्यापाराश्रयः कर्ता। द्वितीये वाक्ये कर्तृद्वयं, किमर्थं भवति कर्तृद्वयं, प्रयोजककर्ता इति पिता, गमयति इति क्रियायाः क्रियाश्रयः पिता। अनन्तरं द्वितीयवाक्ये तत्र इदानीम् अहं तस्य किञ्चित् विवरणं दर्शयामि। अत्र एतत् केवलम् एकवारं पठतु। छात्रः श्लोकार्थं बोधति, गुरुः छात्रं श्लोकार्थं
बोधयति इति अस्ति। अत्रापि एवमेव छात्रः प्रथमं कर्ता, द्वितीये कर्म अभवत्। शिशुः ओदनं भुङ्क्ते, तत्र माता शिशुम् ओदनं भोजयति इति द्वितीयवाक्ये तत्र शिशुः पुनः कर्म। बालः गद्यं पठति, बालः गद्यं पठति, अध्यापकः बालं गद्यं पाठयति। प्रथमवाक्ये बालः इति किमस्ति? प्रथमवाक्ये बालः इति प्रथमा तत्र कर्ता, अनन्तरं द्वितीये वाक्ये सः बालः किं जातम् इदानीं? सः इदानीं कर्म कर्म कर्मसंज्ञा प्राप्ता तत्र। अध्यापकः किं करोति इति अध्यापकः बालः अध्यापकः बालं गद्यं पाठयति इति अस्ति। इतोपि एकं वाक्यं पश्यतु। वृद्धः उपविशति, अत्र अकर्मकक्रिया अस्ति, अत्र अकर्मकक्रिया अस्ति। वृद्धः उपविशति, तरुणः वृद्धम् उपवेशयति इति अस्ति। तरुणः वृद्धम् उपवेशयति इति भवति। तर्हि अत्र सर्वत्र एकं वैशिष्ट्यं नाम सर्वत्र द्विकर्मकत्वम् अस्ति। अत्र अकर्मकक्रिया अस्ति इति कृत्वा एककर्म अस्ति। अन्यत्र सर्वत्र इत्युक्ते प्रथमवाक्यस्य कर्ता द्वितीये वाक्ये कर्म भवति। प्रथमवाक्यस्य छात्रः अत्र छात्रम् इति कर्मत्वं प्राप्नोति। शिशुः शिशुम् इति भवति, बालः बालम् इति भवति, वृद्धः वृद्धम् इति भवति। तर्हि एतस्य नियमः कः? अत्र कथं भवति एतस्य नियमः? अत्र नियमः अस्माभिः ज्ञातः। किं भवति? अन्यन्तकर्ता ण्यन्ते किं भवति? कर्म भवति इति अस्ति। नियमः तु ज्ञातः एतेभ्यः वाक्येभ्यः, कारणम् अत्र अन्यन्तकर्ता अस्ति बालः, अत्र अन्यन्तकर्ता छात्रः, अत्र अन्यन्तकर्ता भुङ्क्ते इत्यत्र शिशुः, पठति इत्यस्य कर्ता बालः अन्यन्तकर्ता, उपविशति इत्यस्य अन्यन्तकर्ता अस्ति वृद्धः। एते सर्वे तत्र ण्यन्तकर्तरि प्रयोगे, ण्यन्त इति अस्ति अत्र गमयति, तत्र बालम् इति कर्म, छात्रम् इति कर्म, शिशुम् इति कर्म, बालम् इति कर्म, वृद्धम् इति कर्म भवति। एषः एव नियमः। तर्हि एवमस्ति अन्यन्तकर्ता, अन्यन्तकर्ता इति अन्यन्तस्य शुद्धधातु, शुद्धधातोः कर्ता सः प्रयोज्यकर्ता इत्युच्यते। किं भवति तस्य नाम? प्रयोज्यकर्ता इति भवति। अत्र अन्यन्त शुद्धधातोः कर्ता, अत्र शुद्धधातुः अस्ति, केवलं गमधातु बुधधातु एवं शुद्धधातु, शुद्धधातोः कर्ता अथवा तस्य किं नाम? प्रयोज्यकर्ता। प्रयोज्यकर्ता भवति सः द्वितीये वाक्ये गमयति इति तत्र ण्यन्तक्रिया अथवा प्रयोजकक्रिया, तस्य कर्ता पिता, अतः सः प्रयोजककर्ता इत्युच्यते। तर्हि द्वितीये वाक्ये प्रथमवाक्ये बालः प्रयोज्यकर्ता, द्वितीयवाक्ये पिता प्रयोजककर्ता। तर्हि अन्यन्त अथवा तत्र प्रयोज्यकर्ता ण्यन्तप्रयोगे किं भवति? कर्म भवति इति। अत्र कर्मसंज्ञां प्राप्नोति इति सामान्यः नियमः। तर्हि एवं तत्र प्रयोगः भवति। विषयः एषः, सर्वेषां धातूनां प्रयोगे एवं नियमः नास्ति। तत्र कश्चन सीमा अस्ति, काचन मर्यादा अस्ति। सा मर्यादा का इति तद् अग्रिमे अस्मिन् प्रकरणे उच्यते। तत्र अन्यन्तकर्ता ण्यन्ते कर्म भवति इति अस्ति। तर्हि तत्र के भवन्ति इति विषये तत्र अग्रिमः नियमः तत्र उच्यते। एकक्षणम्। अत्र पश्यतु, एतदेव सूत्रम् इदानीम् अस्माभिः अग्रे पठनीयमस्ति। गति बुद्धि प्रत्यवसानार्थ शब्दकर्म अकर्मकाणाम्
अणिकर्ता सणौ तत्र धातूनां तत्र निर्णयः अस्ति केषां केषां धातूनां प्रयोगे अयं नियमः भवति तत्र गत्यर्थक धातूनां प्रयोगे भवति पश्यतु अत्र वयं पश्यामः गति बुद्धि प्रत्यवसानार्थ शब्दकर्म अकर्मकाणां धातूनां तत्र योगे किं भवति तत्र प्रयोगे अणि कर्ता स नौ इति कर्म इति अनुवर्तते पूर्वसूत्र कर्मशब्दस्य अत्र अनुवृत्तिः भवति अनुवृत्तिः कर्म इति अनुवर्तते कारके इति अधिकारः कारके अत्र किञ्चित् दोषः अस्ति तत्र कर्म अनुवृत्तिः भवति कर्म इति पूर्वसूत्रात् तत्र अनुवर्तते तर्हि अत्र एवमस्ति एकया दृष्ट्या अत्र नियमत्वमपि अस्ति यदि अन्यन्तकर्ता ण्यन्ते कर्म भवति चेत् तत् केवलं केषां धातूनां गत्यर्थक धातूनाम् अर्थात् गतिक्रिया दर्शनं ये क्रिया गतिक्रियां दर्शयन्ति तादृशः धातवः तेषां प्रयोगे अनन्तरं बुद्धिक्रिया बोधयति इत्यादि इत्यादि तद्भवति तत्र बुद्धिविषयकक्रियाः भवन्ति तादृशक्रियापदानां प्रयोगे तदनन्तरं प्रत्यवसानं नाम भोजनम् इत्यर्थः भक्षणं प्रत्यवसानं नाम भक्षणं तर्हि भक्षणक्रिया यत्र भवति यथा खादति इत्यादि इत्यादि तर्हि तादृश शब्दानां क्रियापदानां प्रयोगे अनन्तरं पुनः शब्दकर्मकधातूनां प्रयोगे शब्दकर्मकधातवः भवन्ति येषां क्रियापदानां कर्म शब्दः भवति इति पाठयति इत्यादि प्रयोगः भवति तत्र अध्यापयति इत्यादि प्रयोगः भवति तत्र कर्म शब्दः भवति इति कृत्वा तत्र शब्दकर्मकाणां धातूनां प्रयोगे तदनन्तरम् अकर्मकाणां धातूनां प्रयोगे तत्र अकर्मकधातवः ये भवन्ति तेषां धातूनां प्रयोगे च किं भवति अणिकर्ता इत्युक्ते अप्रयोजककर्ता अथवा प्रयोज्यकर्ता तस्य कर्तुः निच् प्रयोगे तत्र किं भवति कर्मकारकं भवति इति प्रयोजकक्रियायां कर्मकारकं भवति इति अत्र भवन्तः एतस्य एक बहु सरलया रीत्या अत्र सूत्रार्थः दत्तः अस्ति पश्यतु एतदस्ति गतिक्रिया बुद्धिक्रिया भक्षणक्रिया शब्दकर्मक्रिया तथा अकर्मकक्रिया एतेषां विषये अप्रयोजककर्तुः इति अणिकर्ता इत्यस्य विवरणमस्ति अप्रयोजककर्तुः पूर्वमेव उक्तवान् शुद्धधातोः कर्ता अथवा प्रयोज्यकर्ता तेषाम् अप्रयोजककर्तुः निच् प्रयोगे नाम प्रयोजकक्रिया प्रयोगे अथवा ण्यन्तक्रिया प्रयोगे निच् प्रयोगे तस्य किं भवति प्रयोज्यकर्तुः अथवा अप्रयोजककर्तुः कर्मसंज्ञा भवति कर्मकारकं भवति इति तस्य सूत्रस्य सामान्यः अर्थः तर्हि अत्र सम्पूर्णसूत्रं तु एवं पठनीयं भवति कर्म इति अनुवृत्तिः भवति चेत् एवं भवति पश्यतु गतिबुद्धि प्रत्यवसानार्थ शब्दकर्म अकर्मकाणाम् अणिकर्ता सः नौ किं भवति अणिकर्ता इत्यत्र मुद्रणदोषः अस्ति अणिकर्ता सः नौ कर्म भवति कर्म स्यात् इति कर्म इति तत्र अनुवर्तते कर्म स्यात् इति भवति तर्हि पश्यतु यदा अत्र किञ्चित् इतोपि विवरणं वयं पश्यामः गत्यर्थकाः धातवः इत्युक्ते के तत्र गति केषाञ्चन धातूनां विषये मूलवाक्यस्य यः कर्ता एतत् पश्यतु तत्र मूलवाक्यस्य कर्ता निच् प्रयोगे कर्मसंज्ञां प्राप्नोति तत्र सर्वत्र नास्ति केषाञ्चन अन्यत्र तु कर्ता एव भवति तत्रापि कर्ता एव भवति उभयतापि कर्तृद्वयं भवति तत्र तदपि दर्शयामः वयं तस्य यदा अन्यार्थकधातूनां विषये कथं भवति इत्यपि वयम् अत्र पश्यामः पश्यतु गति इत्यस्य उदाहरणं पश्यतु
गत्यर्थकधातूनाम् उदाहरणे तत्र किं किमस्ति या क्रिया गत्यर्थकाः सन्ति अस्ति या क्रिया गत्यर्थका अस्ति यदा उदाहरणं गम चल इति गच्छति चलति याति इत्यादि तस्याः विषये शुद्धवाक्यस्य कर्ता निच् प्रयोगे कर्मत्वं प्राप्नोति। यदा उदाहरणाय तत्र किं दत्तमस्ति देवदत्तः मन्दिरं याति कृष्णदत्तः देवदत्तं मन्दिरं यापयति इति भवति। पश्यतु प्रथमकर्ता देवदत्तः तत्र शुद्धक्रिया याति अथवा प्रयोज्यक्रिया प्रयोज्यकर्ता देवदत्तः द्वितीये वाक्ये यापयति इति प्रयोजकक्रिया तस्य प्रयोजकक्रियायाः कर्ता अस्ति कृष्णदत्तः कृष्णदत्तः प्रयोजककर्ता तस्मात् कृष्णदत्तः इति तत्र प्रथम प्रयोजककर्ता भवति देवदत्तः प्रयोज्यकर्ता भवति इति कृत्वा तस्य अत्र गत्यर्थकधातोः प्रयोगः अस्ति तस्मादेतस्य कर्मसंज्ञा भवति कर्मणि द्वितीया इति देवदत्तम् इति द्वितीया विभक्ति भवति इति एकम् उदाहरणं। वैयाकरणसिद्धान्तकौमुद्यां भिन्नम् उदाहरणमस्ति तद् अन्तिमं वयं पश्यामः। तत्र द्वितीयम् उदाहरणमस्ति तत्र द्वितीयं वाक्यं पश्यामः। तत्र द्वितीयम् उदाहरणम् एतदस्ति बुद्धि इत्यस्य अस्ति बुद्धि इत्यस्य अस्ति बुद्धि इत्यस्य किं भवति उदाहरणानि या क्रिया ज्ञानार्थे भवति अथवा अवगमनार्थे अस्ति यथा ज्ञातादुः जानाति बुधधातु बोधते विदधातु तत्र किं वदामः विधिज्ञाने इति वेत्ति इति प्रयोगः भवति तस्याः विषये शुद्धवाक्यस्य कर्ता निच् प्रयोगे कर्मत्वं प्राप्नोति। तत्र पश्यतु देवदत्तः वेदं पठति इति उदाहरणमस्ति। देवदत्तः वेदं पठति देवदत्तः वेदं पठति इत्यत्र पठति इति शुद्धक्रिया शुद्धधातु तस्य कर्ता देवदत्तः प्रयोज्यकर्ता। द्वितीयवाक्ये गुरुः वेदं पाठयति इति प्रयोजकक्रिया बुद्ध्यर्थकक्रिया। तर्हि तत्र किं भवति प्रथम प्रयोज्यकर्ता देवदत्तः सः द्वितीये वाक्ये कर्मसंज्ञां प्राप्नोति अनेन सूत्रेण। तर्हि देवदत्तं वेदं पाठयति इति कर्मणि द्वितीया भवति इति तत्र द्वितीयं तत्र देवदत्तशब्दात् तत्र द्वितीया विभक्ति भवति देवदत्तं। तर्हि प्रथमवाक्यं देवदत्तः वेदं पठति गुरुः देवदत्तं वेदं पाठयति इति प्रयोगः भवति। तृतीयम् उदाहरणं प्रत्यवसानम् इत्युक्ते भक्षणं प्रत्यवसानार्थकधातूनां विषयः। प्रत्यवसानं नाम भक्षणम् इत्यर्थः। अत्र भक्षणक्रिया विषयः। भक्षणक्रियायाः विषये शुद्धवाक्यस्य कर्ता निच् भवति सः तस्य निच् प्रयोगे कर्मत्वं प्राप्नोति इति एतत्। यदा उदाहरणं देवदत्तः ओदनं भुङ्क्ते शुद्धधातु भुजधातु तत्र देवदत्तः कर्ता माता देवदत्तं ओदनं भोजयति भुजधातोः प्रयोजकक्रिया अस्ति भोजयति इति क्रियापदं। तर्हि देवदत्तः अस्मिन् वाक्ये किं भवति कर्म भवति। अनेन सूत्रेण गतिबुद्धि प्रत्यवसानार्थ इति सूत्रेण अण्यन्तकर्ता ण्यन्तप्रयोगे कर्म भवति। तर्हि देवदत्तम् इति कर्मणि द्वितीया इति तत्र द्वितीया विभक्ति भवति। माता देवदत्तं ओदनं भोजयति इति अर्थः प्रयोगः भवति। शब्दकर्म इत्युक्ते किं तत् विवरणं दत्तं पश्यामः। सा क्रिया पश्यतु सा क्रिया यस्य कर्मपदं किंचन शब्दस्वरूपं स्यात्। शब्दस्वरूपं कीदृशं भवितुमर्हति श्लोकः काव्यं
ग्रन्थः, गीतं, गद्यं, पद्यम् इत्यादयः एते सर्वे शब्दस्वरूपमस्ति। अर्थात् तत्र शब्दाः सन्ति। श्लोकः शब्दसमूहः, काव्यं, ग्रन्थः, गीतं, तत्र पद्यं, यत्र सर्वत्र किं भवति, शब्दस्वरूपमस्ति तत्र कर्म। तादृश कर्म यत्र भवति तदेव शब्दकर्म क्रियाः इति उच्यन्ते। शब्दकर्मकक्रियाः। यदा उदाहरणाय रामः वेदम् अधीते। रामः वेदम् अधीते। वेदं नाम किम, वेदः नाम किमस्ति, शब्दस्वरूपमस्ति। तत्र शब्दाः सन्ति। वेदः शब्दस्वरूपं। तस्मात् अत्र अधीते इति क्रियापदं कीदृशमस्ति, शब्दकर्म अस्ति। कारण तस्य कर्म शब्दस्वरूपम् अस्ति। छात्रः छात्रः श्लोकं पठति। छात्रः श्लोकं पठति। छात्रः श्लोकं पठति इत्यत्र बुद्धि अस्ति, अत्रापि एतदस्ति। अर्थात् तत्र अधीते इव अस्ति, तत्रापि अस्ति, तदपि अत्रापि अन्तर्भावयितुं वयं शक्नुमः। तस्मात् रामः वेदम् अधीते इत्यत्र उभयतापि भवति। गुरुः रामं वेदम् अध्यापयति। गुरुः रामं वेदम् अध्यापयति। तत्र पश्यतु, रामः प्रथम प्रथम वाक्ये रामः इति कर्ता, प्रयोज्यकर्ता। द्वितीये वाक्ये रामः इति तत्र कर्म अभवत्। तर्हि अन्यन्तकर्ता ण्यन्ते कर्म भवति इति तत्र एवम्। अकर्मकक्रिया, अकर्मकक्रिया इति अस्ति। अकर्मकक्रिया भवति, यस्याः क्रियायाः कर्मपदं न भवितुं सम्भवति तस्याः कर्ता निच् प्रयोगे कर्मपदं प्राप्नोति। यदा रामः हसति, रामः हसति सामान्यं वाक्यं। रामः हसति इत्यत्र हस् धातुः अस्ति। हस् धातुः अकर्मकक्रिया अस्ति। हस् धातोः कर्म तु न भवति। रामः हसति, माता रामं हासयति इति अस्ति प्रयोजकक्रिया। हसति इति शुद्धधातु, हासयति इति ण्यन्तक्रिया, ण्यन्तधातु। तर्हि तत्र पश्यतु, प्रथमवाक्ये रामः कर्ता, द्वितीयवाक्ये रामः कर्म भवति। अन्यन्तकर्ता ण्यन्ते कर्म भवति इति अस्य नियमस्य आधारेण माता रामं हासयति इति अस्ति। एताः, इदानीम् एतत् महत्त्वपूर्णमस्ति। एतदनन्तरम् एताः क्रियाः किं भवति, एताः क्रियाः विहाय अन्यासां विषये शुद्धवाक्यस्य कर्ता निच् प्रयोगे अपि कर्तारूपेण एव अवतिष्ठति, कर्मत्वं कर्मपदं न प्राप्नोति इति अस्ति। तस्मादेव एतत् नियमसूत्रम् इति मया उक्तं। नियमसूत्रम् इत्युक्ते किमस्ति, नियममिति तत्र नियमः क्रियते। कीदृशः नियमः क्रियते, अन्यन्तकर्ता ण्यन्ते कर्म भवति चेत् तत् केवलं गतिबुद्धि प्रत्यवसानार्थ शब्दकर्माकर्मकाणामेव इति तत्र नियमः क्रियते। तत्र एवमस्ति। यदा तस्य यदि एताः क्रियाः विहाय यदि अन्यक्रियाः प्रयोगः भवति इति चिन्तयतु। यदा करोति इति क्रियापदमस्ति। करोति इत्यस्य ण्यन्ते कथं भवति, कारयति। करोति इत्यस्य कारयति इति। अर्जुनः युद्धं करोति इति भवति। वस्तुतः पश्यतु, अर्जुनः युद्धं करोति, कृष्णः युद्धं कारयति। कृष्णः युद्धं कारयति। पूर्वसम्प्रदायानुसारं पूर्वतनवाक्येषु यदा अर्जुनः अत्र कर्म भवितुम् अर्हति स्म, कारण द्वितीये वाक्ये। परन्तु अत्र किमस्ति, क्रियापदं पश्यतु, क्रियापदं करोति इति अस्ति। करोति इति क्रियापदं न गत्यर्थकमस्ति, न बुद्ध्यर्थकमस्ति, न प्रत्यवसानार्थकमस्ति, न शब्दकर्मकमस्ति, न अकर्मकमस्ति। तेन कारणेन तस्य कर्म संज्ञा न भवति। स कर्ता एव भवति। तर्हि कर्ता भवति चेत् तत्र कर्तृकरणयोस्तृतीया इति सूत्रेण तत्र तृतीया विभक्ति भवति अर्जुनेन इति। अस्मिन् वाक्ये कर्तृद्वयमस्ति। कृष्णः इति कर्ता, अर्जुनः अपि कर्ता। परन्तु
कारयति इति क्रियापदेन कारयति इति क्रियापदस्य सम्बन्धः कृष्णः इत्यनेन अस्ति। अर्थात् ति इति क्रियापदं कारयति तस्य व्यापारः अर्थः तत्र कृधातोः तत्र व्यापाराश्रयः अस्ति कृष्णः। तस्मात् ति इति कस्मिन् अर्थे प्रयुज्यते? ति इति कृष्णस्य कारकत्वं भवति तत्र। तस्मात् कृष्णः इति प्रथमा। अर्जुनस्य तथा कृष्णस्य कर्तृत्वं कर्तृकारकत्वम् अभिहितमस्ति। कारयति इति क्रियापदेन तत्र कर्ता अभिहितः। तस्मात् पुनः कृष्णः इति प्रथमा। अर्जुनः अपि कर्ता, परन्तु तस्य कर्तृकारकत्वम् अभिहितं नास्ति। कारणम् एकेन क्रियापदेन एकस्यैव कारकस्य एकस्य कारकस्यैव भवति। अत्र कर्तृकारकद्वयमस्ति। किं किम्? एकं तु कृष्णः अपि कर्ता अस्ति अस्मिन् वाक्ये, सः प्रयोजककर्ता। अर्जुनः अपि कर्ता अस्ति अस्मिन् वाक्ये, सः प्रयोज्यकर्ता। तर्हि प्रयोजककर्तुः तत्र अभिहितत्वम् अस्ति। तस्मात् कृष्णः इति प्रथमः। प्रयोज्यकर्ता अस्ति तत्तु अनभिहितमस्ति। अनभिहितमस्ति इति कृत्वा तत्र कर्तृकरणयोः तृतीया इति तृतीया विभक्ति भवति। एवम् अर्जुनेन इति तृतीया। तर्हि कृष्णः अपि कर्ता, अर्जुनः अपि कर्ता। तर्हि वाक्यं कथं भवति? कृष्णः अर्जुनेन युद्धं कारयति इति अस्ति। कृष्णः अर्जुनं युद्धं कारयति इति प्रयोगः न भवति। कृष्णः अर्जुनं युद्धं कारयति इति प्रयोगः किमर्थं न भवति? अत्र पूर्वोक्तप्रकारेण गत्यर्थक बुद्ध्यर्थक प्रत्यवसानार्थक शब्दकर्म अकर्मक एतेषु कैटेगरी मध्ये एकोपि धातु अत्र नास्ति। तस्मात् किं न भवति? अत्र एतस्य अण्यन्तकर्तुः ण्यन्ते कर्मसंज्ञा न भवति इति अत्र नियमः। इदानीं वयं किञ्चित् अग्रे गच्छामः। इदानीम् एतद् वाक्यम् अस्माभिः आरब्धमासीत्। गतिबुद्धि प्रत्यवसानार्थ शब्दकर्माकर्मकाणाम् अणिकर्ता सणौ इति अस्ति। हैंग अभवत्। अस्तु, तत्र इदानीम् एकक्षणं तद् मम पवर् पायिण्ट् किञ्चित् हैङ्ग् अभवत्। अतः एकक्षणं प्रतीक्षा। हाँ, तर्हि तत्र अन्यन्तकर्ता ण्यन्ते एतद् भवति इति उक्तं। तत्र जस्ट् 1 सेकेण्ड्, अहं पवर् पायिण्ट् रीस्टार्ट् करिष्यामि। भवन्तः द्रष्टुं शक्नुवन्ति खलु? हरि ओम्। आं महोदय। रैट् रैट् महोदय। ओके। रैट्, इतः अत्र पश्यतु, एतद् विवरणं मया कृतं
तदेव तत्र पुनः तद् एकवारं वयं पश्यामः, दृष्ट्वा अग्रे गच्छामः। गतिबुद्धिप्रत्यवसानार्थक गत्यद्यर्थकानां शब्दकर्मकाणाम् अकर्मकाणां च अणौ यः कर्ता सः नौ कर्म स्यात्। गतिः नाम गमनं, बुद्धिः नाम अवगमनं, प्रत्यवसानं नाम भक्षणं, शब्दकर्म नाम यस्य धात्वर्थस्य शब्दः एव श्लोकः, गद्यं, मन्त्रः इत्येवमादयः। तदनन्तरं पुनः अकर्मकः यस्य धात्वर्थस्य कर्म एव न संभवति स एव सूत्रगतपदानाम् अर्थः। तदनन्तरं इदमत्र अवगन्तव्यम् इति अस्ति। तत्र तद्दृष्ट्वा किञ्चित् एतस्य किञ्चित् विवरणम् अहम् उक्तवान्। एतत् सर्वं भवन्तः केवलं भवताम् एकवारम् एक सारांशरूपेण धातुगणे पठिताः धातवः निच् प्रत्ययरहिताः शुद्धधातवः इति उच्यन्ते। यथा गच्छति, पठति इत्यादौ प्रकृतिभूतः धातुः निच् रहितः। अतः अत्र गम इति पठ इति च शुद्ध धातुः इति शुद्धो धातुः इति उच्यते। शुद्ध धातुः एव अन्यन्तः इत्यपि व्यवह्रियते। शुद्धेभ्यः धातुभ्यः प्रेरणार्थे निच् प्रत्ययः विधीयते। एतत् सर्वं मया पूर्वोक्तविषयाणां केवलम् एकवारं तत्र किं वदामि पाठ्यांशाः। तदा ते धातवः ण्यन्ताः अथवा निच् प्रत्ययाः भवन्ति। यथा गमयति, पाठयति, भोजयति इत्यादौ प्रकृतिभूतः धातुः निच् सहितः भवति। अतः अत्र कथं धातुः भवति? गम प्लस् इ गमि निच्। पठ अहं प्रथमं दर्शितवान् एतत्। पठ पाठि, भुज भोजि इति निच् प्रत्ययेन सहितः इति कृत्वा ण्यन्ताः इत्युच्यन्ते। चुरादपिरपि शुद्धधातुरेव। तत्र पश्यतु, चुरादिगणः अस्ति, चुरादिगणेपि निच् अस्ति, परन्तु तत्र अयम् अर्थः नास्ति। यदा चुरुधातोः चोरयति इति प्रयोगः भवति, परन्तु चोरयति इत्यस्य चुरादिगणे दशमगणे यः प्रयोगः अस्ति तस्य प्रेरणार्थः नास्ति। चोरयति इत्युक्ते चोरणं करोति इत्येव अर्थः। कथयति, कथयति इति प्रयोगः अस्ति, तत्र शुद्धार्थः। कथयति इत्युक्ते वदति, पठ वदति इत्यर्थः। तर्हि चुरादिगणस्य निच् इति स्वार्थे अस्ति, तत्र प्रयोजक अर्थः नास्ति, प्रेरणार्थः नास्ति इति एवमस्ति। अन्यन्तानां धातूनां कथम् अस्ति? तत्र प्रयोज्यकर्ता इति उच्यते। ण्यन्तानां धातूनां कर्ता प्रयोजककर्ता इति व्यवह्रियते। यथा बालः विद्यालयं गच्छति इत्यत्र बालः प्रयोज्यकर्ता। पिता बालं विद्यालयं गमयति इत्यत्र पिता प्रयोजककर्ता। एवं च गत्यर्थकानाम् अवगमनार्थकानां भक्षणार्थकानां शब्दकर्मणां कर्मकाणाम् अकर्मकाणां च प्रयोज्यकर्ता प्रयोजककर्तुः क्रियां प्रति कर्मसंज्ञको भवति इति सूत्रस्य फलितार्थः। अर्थात गतिबुद्धिप्रत्यवसानार्थ शब्दकर्माकर्मकाणाम् अणिकर्तासणौ इति सूत्रस्य फलितः अर्थः नाम एतदस्ति। किं? गत्यर्थकानाम् अवगमनार्थकानां भक्षणार्थकानां शब्दकर्मकाणाम् अकर्मकाणां च प्रयोज्यकर्ता प्रयोजककर्तुः क्रियां प्रति कर्मसंज्ञको भवति इति सूत्रस्य अर्थः। तर्हि पुनः एतस्य इदानीम् एकैकं वाक्यं स्वीकृत्य अस्माभिः किञ्चित् एतस्य चर्चा करणीया अस्ति। अहं पश्यामि एतां चर्चां वयम् अस्माकम् अग्रिमे वर्गे कुर्मः। किञ्चित् एका सूचना तु अस्ति। अहं गणे एकं सन्देशं प्रेषितवान् आसम्। तत्र एकं सूचितवान्, भवन्तः के सन्ति अहं न जानामि, बहुना मम परिचयः एव नास्ति, तस्मात् ये तत्र वर्गम् आगच्छन्ति ते किञ्चित् स्वपरिचयं मम
वैयक्तिक एतत् मध्ये प्रेषयतु इति। संस्कृतविद्यापीठस्य छात्राणां कृते एतस्य आवश्यकता नास्ति कविकुलगुरु। कारणं मम पूर्वतनवर्गेषु भवन्तः सन्ति इति कृत्वा भवतां तस्य विवरणस्य आवश्यकता नास्ति। आल्मोस्ट् भवतां सर्वेषां मम परिचयः अस्ति। ये इदानीम् अस्मिन् वर्गे नवीनतया ये सन्ति ते केचन कृतवन्तः, केचन न दृष्टवन्तः स्युः, अथवा भाषासमस्यामपि न। भवन्तः आङ्ग्ले वा हिन्दी माध्यमेन वा कन्नड वा तेलुगु वा न लिखन्तु, कारणम् अहं तस्य लिपिं पठितुं न शक्नोमि। तेन कारणेन अन्यत् सर्वं चलति। तत्र कदाचित् केचन सङ्कोचम् अनुभवन्ति, अहं संस्कृतेन लिखामि चेत् दोषः भवति वा इति। तत्र भवतां नाम, भवन्तः किं कुर्वन्ति, किं पठन्ति, कुत्र अस्ति इति लिखति चेत् किमपि अहं ज्ञातुं शक्नोमि, अहम् एतान् जनान् अहं पाठितवान् इति अहं ज्ञातुं शक्नोमि इति कृत्वा एकछात्रशिष्ययोः आचार्य शिष्याणां परिचयः भवति इति कृत्वा भवतां मुखम् इत्यादिकम् अहं तु न जानामि, सर्वे अन्धकारे सन्ति, केवलं नाम्ना तु जानामि तावदेव। कदाचित् मम मुखं भवतः परिचिन्वन्ति इति कृत्वा कदाचित् कुत्रचित् मार्गे पश्यन्ति चेत् भवन्तः स्वयं माम् आहूय वार्तां एष महोदय अहं भवतः वर्गे भवामि इति। तेन कारणेन किञ्चित् एतादृशं परिचयं भवन्तः कुर्वन्ति तर्हि अहं तस्य एकं रेकार्ड् करिष्यामि। तद् आधारेण मम किञ्चित् यदा वाट्सप् गणः अपि रीशेड्यूल् करणीयमस्ति, कारणं तत्र बहु अधिकजनाः सन्ति, ते वस्तुतः वर्गं प्रति न आगच्छन्ति। तत् केवलं तत्र नाममात्रं योजयित्वा प्रातःकाले सम्यक् निद्रां कुर्वन्ति। नामगणे स्थापयित्वा निद्रां कुर्वन्ति इति पठनं न भवति। तद् अहमपि न जानामि जनाः किमर्थम् एक लिङ्क् प्रेषयति, शीघ्रं गत्वा तत्र आत्मानं योजयन्ति। आत्मानं योजयित्वा तत्र किं कर्तुम् इच्छन्ति इति न जानन्ति। तस्य मम इदानीमपि तस्य बहु हासः भवति तस्मिन् विषये। कुत्रचित् एक लिङ्क् भवान् अद्य प्रेषयतु वाट्सप् ग्रूप् इति, अद्य श्वः आरभ्य एकः वर्गः अस्ति, भवन्तः यदि इच्छन्ति सर्वे तत्र आगत्य योजयन्ति आत्मानं, परन्तु वर्गे न दृश्यन्ते। तत् किमर्थं, तेन किं क्रेज़् भवति, तेन कः आनन्दः, यदि मम तत्र विषयः एव नास्ति किमर्थम् अहम् आत्मानं तत्र योजयामि, वृथा मम मोबैल् मध्ये किमर्थं भारः भवति इति अहं तस्मिन् विषये तस्य रहस्यम् एतावत्पर्यन्तं न ज्ञातवान्। कदाचित् अहं किञ्चित् भवतां पीडी इव कदाचित् नास्मि इति कृत्वा अहं तस्य टेक्निकल् कोऽपि लाभः अस्ति वा न वा इति अहं न जानामि। यत् एवं मम टेक्निकल् ज्ञानम् अस्ति तदाधारेण मम दृष्ट्या तद् वृथा प्रयत्नः, वृथा श्रमः, केवलं तत्र किमपि न भवति। तत्र केवलं सप्ताहे कदाचित् एकवारम् अहं लिखामि, श्वः वर्गः नास्ति, अद्य वर्गः अस्ति, अथवा श्वः समयपरिवर्तनमस्ति। तदर्थं सः गणः केवलं वर्गं प्रति ये आगच्छन्ति तेषां कृते इन्फर्मेशन् निमित्तं तत्। तत्र वाट्सप् गणे अहं न पाठयामि, न मम वर्गाः अपि तत्र पोस्ट् भवन्ति। मम वर्गाणां सर्वं रेकार्डिङ्ग् भवति। एतद् यदा पूर्णं भवति तदा अहम् ओपन् करिष्यामि, भवन्तः अपि तस्य एक्सेप्ट् कर्तुं शक्नुवन्ति। यदस्य पूर्णं रेकार्डिङ्ग् वर्तमानमस्ति तदहं पुनः भवतः आन्लैन् मध्ये तदपि प्राप्नुवन्ति। सो मम भवतां पुरतः निवेदनं, ये जनाः तत्र आगच्छन्ति ते तत्र स्वपरिचयं न दत्तवन्तः, कृपया मम वैयक्तिक, कारण गणे स्थापयन्ति चेत् समस्या का इत्युक्ते ते पुनः तत्रापि एते सर्वे तत्र लिखन्ति, तर्हि वर्गं प्रति के आगच्छन्ति के न आगच्छन्ति इति अहम् अवगन्तुं न शक्नोमि इति कृत्वा अत्र नामानि दृश्यन्ते परन्तु नम्बर् नास्ति। वाट्सप् गणे नम्बर् अस्ति परन्तु नाम नास्ति। तर्हि एतद्द्वयं लिङ्क् करणीयं चेत् मम एवं किञ्चित् साहसं तु करणीयमेव। तदर्थमेव एषः श्रमः मम। तदनन्तरं ये अन्ये वर्गं प्रति रेगुलर् न आगच्छन्ति तान् गणात् अहं निष्कास्य, इदानीं गणद्वयमस्ति, तस्य आवश्यकतापि नास्ति, एकः गणः पर्याप्तः भवति इति मम भवतां पुरतः एकः निवेदनं। तावदेव। इदानीं वयं शान्तिमन्त्रेण समापयामः।